ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ವೃದ್ಧಿಯೋಗವು ಅಧಿಕ ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಅಭಿವೃದ್ಧಿಯನ್ನು ಕೊಡುತ್ತದೆ. ನಾನು ಇದನ್ನು ಹೇಳಿದ್ದು ಯಾಕಂದ್ರೆ ಇವತ್ತು ವೃದ್ಧಿಯೋಗದ ಶನಿವಾರ. ಈ ದಿನ ನಾವು ಶ್ರೀ ಆಂಜನೇಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಆಂಜನೇಯ ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 1000 ಪಟ್ಟು ಅಧಿಕ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ. ಜೀವನದಲ್ಲಿ ಏಳಿಗೆ ಕಂಡುಬರುತ್ತದೆ, ವ್ಯಾಪಾರದಲ್ಲಿ ಅಭಿವೃದ್ಧಿಯಾಗುತ್ತದೆ, ಧನಧಾನ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಸಮೃದ್ಧಿ ಕಂಡುಬರುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಸಂಜೆಯೂ ಕೂಡ ಸಾಧ್ಯವಾದರೆ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈಗ ಯಾವ ಪಕ್ಷ ನಡೆಯುತ್ತಿದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ ಕೃಷ್ಣ ಪಕ್ಷ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಹಾದೇವ ಶಿವ. ಮಹಾದೇವ ಶಿವ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ವೃದ್ಧಿಯೋಗದ ಅಧಿಪತಿ ದೇವರು ಯಾರು? ಎ ಸೂರ್ಯದೇವರು, ಬಿ ಚಂದ್ರದೇವರು, ಸಿ ಇಂದ್ರದೇವರು, ಡಿ ಕುಬೇರ ದೇವರು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಆಂಜನೇಯ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಆಂಜನೇಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ದೀಪವನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ದೀಪವನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय. ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ನಿಮ್ಮ ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. ಪುಣ್ಯಕೀರ್ತಿ ಪುಣ್ಯಗೀತಿರ್ಜಗತ್ಪಾವನ ಪಾವನಃ ದೇವೇಶೋ ಮಿತರೋ ಮಾಥ ರಾಮ ಭಕ್ತ ವಿಧಾಯಕಃ ಲಕ್ಷ್ಮಣ ಪ್ರಾಣದಾತಾ ಚ ಸೀತಾ ಜೀವನ ಹೇತುಕಃ. पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरोमाथ रामभक्तविधायकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। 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 पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरोमाथ रामभक्तविधायकः। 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 लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरोमाथ रामभक्तविधायकः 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 लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः। देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरो माथ रामभक्तविधायकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। पुण्यकीर्तिः पुण्यगीतिर्जगत्पावनपावनः देवेशो मितरोमाथ रामभक्तविधायकः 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 लक्ष्मणप्राणदाता च सीताजीवनहेतुकः।